श्री गुरुभ्यो नमः। ब्रह्मसूत्र शांकर भाष्य व्याख्यानम् अद्वैतभूषणम् अस्माभिः पठ्यमानमस्ति। तत्र दशमपुटे अस्माभिः आरम्भणीयमस्ति अद्य। ननु तथापि इत्यत्र ननु तथापि लोके शिष्टानाम् अभिमतकार्यारम्भसमये तदुचित मङ्गलाचरणदर्शनात् तदकरणे भाष्यकारस्य अशिष्टत्वेन व्याख्येय सूत्रार्थे अप्रतिपत्ति विप्रतिपत्ति अन्यथा प्रतिपत्त्यादि संभावनया च अनुपादेय वचनत्व प्रसंगः इति ननु इति एका शंका। एवं अस्माभिः शिष्टाचारः दृश्यते यत् शिष्टाः किमपि अभिमतं कार्यं यदा आरभन्ते तदा कार्यानुरूपं मङ्गलाचरणं कृत्वैव तत्कार्यं प्रारभन्ते इति दृश्यते। अभिमत कार्यारंभ समये तदुचित मंगलाचरण दर्शनात् अयं भवति शिष्टाचारः। परन्तु विशिष्य ग्रन्थकाराः ग्रन्थ प्रारम्भे एव मंगलश्लोकं लिखन्ति। तेन किं ज्ञायते? अवश्यं शिष्टाचारः अयं परिपालनीयः अन्यैरपि इति। एवं स्थिते ब्रह्मसूत्र भाष्यस्य आरम्भे भाष्यकाराः मङ्गलाचरणं किमपि न कृतवन्तः। केवलं साक्षादेव युष्मदस्मत् प्रत्ययगोचरयोः इति भाष्यम् आरब्धवन्तः। एवञ्च तदकरणे मङ्गलाचरण अकरणे भाष्यकारस्य अशिष्टत्वेन शिष्टाचारं न परिपालयन्ति चेत् भाष्यकाराः शिष्टाचारोल्लङ्घिनः स्युः, तथा च अशिष्टत्वम् आपतति भाष्यकाराणाम्। अस्तु, तेन किं? ग्रन्थस्थो समीचीनः अस्तु इत्युक्ते व्याख्येय सूत्रार्थे अप्रतिपत्ति विप्रतिपत्ति अन्यथा प्रतिपत्त्यादि संभावनया च अशिष्टत्वेन इति एकम्। अनन्तरम् अपरा एका संभावना उच्यते। एतद् भाष्यकारेण यत् प्रतिपाद्यते तर्हि भाष्यकाराः अपि सामान्यजनवदेव भवन्ति इति कृत्वा विशिष्य वेदांत प्रतिपाद्ये विषये तेषामपि अस्मदादिवत् क्वचिद् अप्रतिपत्तिः प्राप्नोति, क्वचिद् विप्रतिपत्तिरपि संभाव्यते, अन्यथा प्रतिपत्तिरपि संभाव्यते। अस्माकं लोके एवं दर्शनम् अस्ति। बहवः एकं विषयं यदा शृण्वन्ति तदा केचित् उक्तं विषयं सम्यक् जानन्ति, केचित् नैव जानन्ति। तेषां भवति अप्रतिपत्तिः। केषाञ्चित् किं भवति इत्युक्ते उक्ते विषये विरोधप्रतिपत्तिर्भवति, तद्भवति विप्रतिपत्तिः इति। भवदुक्तं न समीचीनम् इति ते खण्डयन्ति। एवं केचित् किं कुर्वन्ति, विरोधं न प्रदर्शयन्ति, किन्तु उक्तस्य अर्थस्य अन्यथैव प्रतिपत्तिः तेषां जायते। एवञ्च एतत् सर्वमपि अत्र सम्भाव्यते भाष्ये। तथा च भाष्यकाराणाम् अशिष्टत्वमस्ति इति कृत्वा तदीयवचनम् अस्माकम् उपादेयं न भवति। किञ्च अशिष्टप्रणीतग्रन्थे अप्रतिपत्ति विप्रतिपत्त्यादिकं ग्रन्थकर्तुः सम्भाव्यते इति तेनापि अनुपादेयवचनत्वं भाष्यकाराणाम् आपद्यते इति। तथा च मङ्गलाचरणं किमर्थं न कृतम् इति तावदेव विषयः। समाधानमुच्यते नैषदोषः। अध्यासाक्षेपार्थ युष्मदस्मदित्यादि भाष्ये प्रवृत्तस्य सर्वोपप्लवरहितम् आत्मानं प्रतिपद्यमानस्य भगवतः भाष्यकारस्य सर्वदा सर्वकार्येषु इत्यादि स्मृति प्रतिपाद्य तत्वानुस्मरण लक्षण मंगलाचरणे सत्यन्तं सति इति शेषः। कुतो वा अशिष्टत्वं कुतश्च अप्रतिपत्त्यादि शंका। अत्र एवं वर्तते। मंगलाचरणं भाष्यकारेर्न कृतम् इति न वक्तुं शक्यते। मंगलाचरणस्य श्लोकरूपेण ग्रन्थे निबन्धनमात्रं न कृतम्। अतः ते अपि शिष्टाचारम् अनुसृत्य ईश्वर गुरुवादि नमस्कारान् कृत्वैव भाष्ये प्रवृत्ताः स्युः इति एकम्। यदि तत्
केवलम् ऊहमात्रम् इति चिन्त्यते तदा युष्मदस्मत्प्रत्ययगोचरयोः इति यद्भाष्यमस्ति तत्रैव परममङ्गलरूप परब्रह्म शुद्ध चैतन्य स्वरूप परब्रह्म अनुस्मरणरूपं मङ्गलं वर्तते। अतः तेनैव शिष्टाचारः भाष्यकारैः परिपालितः इति ज्ञातुं शक्यते। कथम्? अत्र प्रथमतः अध्यासाक्षेपभाष्यं वर्तते। अध्यासाक्षेपार्थम् आत्मतत्त्वम् अनुस्मृतं भाष्यैः। ईदृशे आत्मतत्त्वे अनात्माध्यासः न संभवति। तत्र भाष्यं किमर्थ युष्पदस्मत्प्रत्ययगोचरयोः विषयविषयिणोः इत्यादिरूपेण यद्भाष्यमस्ति तत्र कीदृशम् आत्मतत्त्वं निरूप्य तस्मिन् अध्यासो न संभवति इति उच्यते इत्युक्ते इदमेव आत्मतत्त्वं सर्वोपप्लवरहितम् आत्मानं प्रतिपद्यमानस्य शुद्धचैतन्यमात्रम् विषयविषयिणोः इति अनेन चैतन्यस्वरूपत्वम् आत्मनः उक्तम्। एवञ्च सर्वोपप्लवरहितम् आत्मतत्त्वं भाष्यकारैः अत्र युष्मदस्मत्प्रत्ययगोचरेण अध्यासाक्षेपार्थं स्मृतं वर्तते। तथा च एतादृशमङ्गलम् एतदपेक्षया किं परमं मङ्गलं भवति? एवञ्च तादृशमङ्गलस्य अनुस्मरणं भाष्यकारैः कृतमिति कृत्वा इदमेव मङ्गलाचरणं भाष्यकाराणाम्। अस्तु, इदं मङ्गलं भवति वा इत्युक्ते भवति। कथं? सर्वदा सर्वकार्येषु नास्ति तेषाम् अमङ्गलम्, येषां हृदि स्थो भगवान् मङ्गलायतनो हरिः इति स्मृतिः अस्ति। एवञ्च एतत् स्मृत्यनुसारेण भाष्यकाराणां हृदये ईदृशम् आत्मतत्त्वं स्फुरदेव वर्तते इति कृत्वा तेषां मङ्गलाचरणस्य एतदपेक्षया पृथक् मङ्गलाचरणस्य काप्यपेक्षा नास्ति। इदमेव मङ्गलं सम्पन्नमस्ति। अतः शिष्टत्वं भवत्येव। स्मृतिप्रतिपाद्यत्व किमस्ति? सर्वदा सर्वकार्येषु इत्यादि स्मृतिप्रतिपाद्य तत्त्वानुस्मरणलक्षणमङ्गलाचरणे सति विद्यमान तत्तु वर्तते। मङ्गलाचरणम् अस्ति इति कृत्वा कुतो वा शिष्टत्वं भाष्यकारस्य नापद्यते। कुतश्च अप्रतिपत्त्यादिशङ्का। एतादृशमङ्गलाचरणं यत्र वर्तते तद्वशेन ग्रन्थानां सम्यक् प्रसिद्धिर्भवति, अध्येतॄणां सम्यक् अवबोधो भवति इति फलं निरूप्यते प्राचीनैः। तथा च अप्रतिपत्तिविप्रतिपत्त्यादिशङ्कापि भाष्यकाराणाम् अत्र न सम्भवति। ते सम्यक् ज्ञात्वा एव भाष्यं लिखन्ति इति पूर्वोक्तः दोषः कोऽपि नास्ति। तस्मात् उक्त सर्वदोषरहितम् इदं इतः परं व्याख्यानम् आरभ्यते। अत्र युष्मदस्मदित्यादि तथापीत्यन्तः अध्यासाक्षेपार्थः। सर्वप्रथमम् अध्यासस्य आक्षेपं कृत्वा समाधानं भाष्येण कृतमस्ति। तत्र अध्यास आक्षेपभागः वर्तते। तथापि इत्यतः प्राक्तनः भागः। तथापि इत्यादि लोकव्यवहारः इत्यन्तः समाधानार्थः भाष्यभागः। तत्र युष्मदस्मत् इति प्रत्यक् परागरूपविरोधः उक्तः। मया प्रागेव उक्तं युष्मत्प्रत्ययगोचरः इत्युक्ते अनात्मा, अस्मत्प्रत्ययगोचरः इति आत्मा। अत्र प्रत्यक्त्वम् आत्मनः प्रत्यक्त्वम्, आत्मा नाम प्रत्यगात्मा, अन्यः सर्वोऽपि देहादिः पराक् नाम अनात्मा। अनेनैव उभयोर्विरोधः उक्तः। विरुद्धस्वभावत्वम् उभयोः अवगतम्। विरोधः उक्तः इत्युक्ते प्रत्यक्त्वेन पराक्त्वेन च आत्मानात्मनोर्विरुद्धस्वभावत्वं वर्तते। अनन्तरं गोचरः इत्यनेन किञ्चित् प्राक् त्यक्तं प्रत्यक् युष्मदस्मत् तावदेव युष्मदस्मत् प्रत्ययगोचर इति युष्मदस्मत् इत्यनेन अयमर्थः लब्धः। किं? प्रत्यक्त्वेन पराक्त्वेन च विरुद्धस्वभावत्वम् आत्मानात्मनोः उक्तम्। पुनश्च प्रत्ययः इति पदं वर्तते अग्रे। तत्र प्रत्ययपदस्यापि द्वेधा व्युत्पत्तिः इष्यते। प्रत्यय इत्यनेन भाव कर्म व्युत्पत्तिभेदात् प्रतीतिरूपत्वं प्रतीतिकर्मत्वं
विरोधः उक्तः। अत्र प्रत्ययः इति भावे प्रत्ययः क्रियते चेत् प्रत्ययशब्दस्य प्रतीतिः इति अर्थो भवति। प्रतीयते इति प्रत्ययः इति कर्मणि प्रत्ययः क्रियते चेत् प्रतीति विषयः इत्यर्थः भवति। एवञ्च अत्र उभयमपि ग्राह्यम्। अत्र अस्मदर्थः इति यः उक्तः आत्मा प्रतीतिरूपः चैतन्यरूपः, परन्तु युष्मदर्थः प्रतीति विषयः प्रतीतिं प्रति कर्मभूतः वर्तते। एवञ्च अनेनापि रूपेण आत्मानात्मनोः विरुद्धस्वभावत्वं वर्तते। गोचरः इत्यनेन प्रत्यक्त्व पराक्त्व व्यवहारतो विरोधः उक्तः। पूर्वं प्रत्यक्त्वं पराक्त्वम् इति वस्तुस्थित्या विरोधः उक्तः, व्यवहारतोपि विरोधः गोचरशब्देन उच्यते। प्रत्यक्त्वेन पराक्त्वेन च व्यवहारोऽपि अस्ति। तेनापि विरुद्धस्वभावत्वम् आत्मानात्मनोः ज्ञायते। आत्मानात्मनोः विषयविषयिणोः सहावस्थिततादात्म्य अयोग्यत्वमेव विरोध इति प्रदर्शनार्थं विषयविषयिणोः इत्युक्तम्। अत्र विरोधः कीदृशः विरोधः? विरुद्धस्वभावत्वं बध्यघातकलक्षणविरोधो वा सहानवस्थानरूपो विरोधो वा प्रसिद्धः लोके। मूषकमार्जारयोः बध्यघातकभावः विरोधः। मूषकः भवति चेत् मार्जारः आगत्य तं भक्षयति, बध्यघातकभावः अस्ति, अनयोः विरोधः अस्ति। अयं विरोधः अत्र नास्ति। आत्मानात्मनोः आत्मना अनात्मा नश्यति, अनात्मना आत्मा वा नश्यति, एवं नास्ति। अतः बध्यघातकलक्षणो विरोधः नास्ति। सहानवस्थानलक्षणः अपरो विरोधः। यथा घटत्व तदभावयोः एकत्र वृत्तिर्न भवति। यत्र घटत्वमस्ति तत्र घटत्वाभावो न भवति, यत्र घटत्वाभावो अस्ति तत्र घटत्वं नास्ति। एवञ्च घटत्व तदभावयोः एकस्मिन् अधिकरणे विरोधो नास्ति। यदि भावयोरूपयोर्वक्तव्यं तदा घटत्व पटत्वयोर्विरोधः। विरोधो नाम सामानाधिकरणे नास्ति। कुत्रापि घटत्वं पटत्वम् एतदुभयम् एकस्मिन् अधिकरणे भवितुं नार्हति। तथा च अत्र उभयोः सहानवस्थानम् उच्यते वा इत्युक्ते तदपि न। सहानवस्थानं कथं वक्तुं? आत्मापि अस्ति अत्रैव अस्ति, अनात्मापि अत्रैव अस्ति। तथा च सहावस्थितत्वात् सहानवस्थानलक्षणः विरोधः अपि नास्ति। तर्हि कीदृशो विरोधः? विरुद्धस्वभावत्वं कीदृशम् इत्युक्ते तादात्म्य अयोग्यत्वमेव विरोधः। आत्मा अनात्मतादात्म्यं न स्वीकरोति, अनात्मापि आत्मतादात्म्यं न सहते। तथा च आत्मानात्मनोस्तादात्म्य अभावः यः वर्तते तदेव विरुद्धस्वभावत्वम् इति उच्यते। इति प्रदर्शनार्थं विषयविषयिणोः इति उक्तम्। उभयोः भेदग्रहः वर्तते, भिन्नत्वं वर्तते, अतः तादात्म्यं नास्ति। तथा च विरुद्धस्वभावत्वात् न आत्मानात्मनोः अध्यासनिमित्तसादृश्यसम्भवः। एवञ्च अनेकधा विरुद्धस्वभावत्वं यस्मात् अस्ति तस्मात् अनयोः सादृश्यं नास्ति। अध्यस्यमान अधिष्ठानयोः सादृश्यं भ्रमं प्रति कारणम् इति दृश्यते। अतएव शुक्तौ रजतस्य अध्यासो भवति, गजस्य अध्यासो भवति वा? न भवति। यतः गजस्य शुक्तेश्च किमपि सादृश्यं नास्ति। एवञ्च पुरतः विद्यमानस्य रजतेन सह सादृश्यम् अस्ति इति कृत्वा तत्र तदध्यासो भवितुम् अर्हति। एवञ्च प्रकृते विरुद्धस्वभावत्वादेव आत्मानात्मनोः आत्मनः अनात्मनश्च अध्यासप्रयोजकं सादृश्यं नास्ति इति उक्तं भवति। अत एव न विवेक अग्रहः। सादृश्यम् अपि नास्ति, भेद अग्रहः अपि नास्ति। भेदग्रहः एव वर्तते। इदमन्यते तदन्यते इति सम्यक् भेदग्रहो वर्तते। कुतः? तादात्म्य अभावात्। तादात्म्यं नास्ति खलु। तादात्म्यम् अस्ति चेत् कदाचित् भेदाग्रहो भवेत्, परन्तु अत्र तथा नास्ति। तादात्म्याहित संस्काराभावाच्च विवेकग्रहः वर्तते चेत् तर्हि विवेको नाम भेदः। भेदग्रहः अस्ति चेत् भेदे एव अस्ति।
भेद एव अस्ति इत्येतत् सम्यक्, यतः तादात्म्यं नास्ति चेत् भेद एव भवति। अस्तु, तादात्म्याहितसंस्काराभावाच्च इति तृतीयो हेतुः अध्यासस्य उच्यते। यस्य अध्यासः तद्विषयकसंस्कारोऽपि अध्यासं प्रति कारणम्। यः पूर्वं रजतं दृष्टवान् अस्ति, यस्य पूर्वं रजतज्ञानमस्ति, तस्य रजतसंस्कारो भवति। तादृशसंस्कारवतः पुरुषस्यैव शुक्तौ रजतभ्रमः भवति। येन रजतमेव न दृष्टम् अस्ति, तस्य तु शुक्तौ अकस्मात् रजतभ्रमः न भवति। प्रकृते च आत्मानात्मतादात्म्यविषयकसंस्कारः अस्य नास्ति इति कृत्वा, यथा तादात्म्यमेव नास्ति खलु, तदनुभवोऽपि नास्ति, तज्जन्यः संस्कारोऽपि नास्ति इति कृत्वा तादात्म्याहित संस्काराभावात् अग्रे अध्यासो भवितुं अर्हति। एवञ्च अध्यासस्य कारणं सादृश्यं नास्ति, विरोधी भेदग्रहः वर्तते, भेदाग्रहः कारणं तन्नास्ति, तादात्म्याहित संस्कारोऽपि नास्ति। तथा हि एतत् सर्वम् इदानीम् अनुमानेन साध्यते। आत्मानात्मानौ न वस्तुतस्तादात्म्यवन्तौ, अनयोस्तादात्म्यं नास्ति। तादात्म्य अयोग्यत्वलक्षण विरुद्ध स्वभावत्वात्, स्वभावेव विपरीतः वर्तते आत्मानात्मनोः, कथं तादात्म्यं सम्भवति इति। तमः प्रकाशवत्, तमः अन्धकारः, प्रकाशः आलोकः, उभयोस्तादात्म्यं भवति वा? न भवति खलु, विरुद्धस्वभावत्वात्। अत एव तद्धर्माणामपि इतरेतरत्र इतरेतरस्य भावानुपपत्तिः परस्परत्र इति एभिः योजितमस्ति। अन्यत्र किं भवति? इतरस्य इतरत्र भावः इत्युक्ते इतरस्य अन्यधर्मस्य अन्यस्मिन् धर्मिणि भावः न सम्भवति इति इतरेतरभावानुपपत्तिः। अत्र व्याख्याने इतरेतरत्र परस्परं इतरेतरस्य नाम स्वयं अर्थः उभयोर्विषये उच्यते। आत्मनि अनात्मधर्मस्य भावः न सम्भवति, अनात्मनि आत्मधर्मस्यापि भावः न सम्भवति। एवञ्च इतरेतरत्र इतरेतरस्य भावानुपपत्तिः इति अध्यासव्यापकाभावात् अध्यासो नोपपद्यते। यत्र व्यापकं नास्ति तत्र व्याप्यमपि नास्ति इति नियमः। वह्निः व्यापकः खलु धूमस्य, तर्हि वह्निः नास्ति चेत् धूमोऽपि नास्ति। एवमेव अध्यासस्य व्यापकतया एतादृश कारणानि सन्ति, तर्हि यत्र एतानि कारणानि न सन्ति तत्र अध्यासोऽपि नास्ति इति पूर्वपक्षी साधयति। तदा प्रश्नः, ननु तमः प्रकाशयोः भावाभावरूपत्वात् तादात्म्यं तदनुभवो वा मास्तु, आत्मानात्मनोस्तु भावयोः तादात्म्याभावे नायं दृष्टान्तः इति चेत् भवता किमुक्तम्? आत्मानात्मानौ न वस्तुतस्तादात्म्यबन्धौ तादात्म्य अयोग्यत्वलक्षण विरुद्धस्वभावत्वात् तमः प्रकाशवत् इति उक्तम्। दृष्टान्तः न समीचीनः। दृष्टान्ते तमः नाम किं? प्रकाशस्य अभावः। तार्किकाः एवमेव वदन्ति। एवञ्च प्रकाशस्य अभावः एव तमः। प्रकाश तदभावयोः विरुद्धस्वभावत्वं समीचीनं युज्यते, परन्तु आत्मानात्मनोस्तु भावाभावरूपत्वं नास्ति। प्रतियोगी भावः प्रतियोगी, अभावः तद् अनुयोगी। एवञ्च भावाभावरूपत्वं नाम प्रतियोग्यभावरूपत्वं नास्ति इति कृत्वा उभयोरपि भावरूपत्वमेव अस्ति इति कृत्वा तादात्म्यं तदनुभवो वा आत्मानात्मनोः भवितुमर्हति खलु। भावयोः आत्मानात्मनोस्तु तादात्म्य अभावे अयं दृष्टान्तो न भवति। भावयोर्द्वयोः तादात्म्यं नास्ति इत्यत्र भावयोर्द्वयोरेव तादात्म्याभावः दृष्टान्तीकर्तव्यः। भावाभावयोः तादात्म्याभावः कथं दृष्टान्तीक्रियते? सः सदृशः दृष्टान्तो न भवति खलु इति शङ्का। तत्र उच्यते न तमसः अभावत्वासिद्धेः तमः प्रकाशवत् इति तमः प्रकाशयोर्भावयोरेव तादात्म्याभावः दृष्टान्तत्वेन विवक्षितः। तमः अपि भावरूपम्, यथा प्रकाशः भावरूपः तथा तमः अपि भावरूपम् अत्र विवक्षितम्।
तथा च भावयोरेव तमः प्रकाशयोः विरुद्धस्वभावत्वं दृष्टान्तीकृतम् इति कृत्वा साम्यं वर्तते दृष्टान्तदार्ष्टान्तिकयोः। तदेव उच्यते तमसः अभावत्वं न सिद्ध्यति प्रकाशाभावस्तमः इति वक्तुं न शक्यते। कुतः? उपचया उपचयाद्यवस्थावत्वात् रूपवत्वाच्च द्रव्यत्वेन भावरूपत्वात्। अत्र अनेके हेतवः उच्यन्ते। तमसि अस्माभिः अत्र उपचयापचयादि अवस्थाविशेषः नाम तारतम्यम् अनुभूयते। गाढं तमः, अन्धतमः, अन्धन्तमः इति उच्यते। ध्वान्ते गाढे अन्धतमसं तदपेक्षया क्षीणन्तमः यदा वर्तते तदा अवतमसम् इति प्रयोगः क्रियते। एवञ्च अल्पं किञ्चिदिव तमः वर्तते तदा अवतमसम् इति उच्यते। अतीव गाढं वर्तते अन्धतमसम् इति उच्यते। तर्हि एवं रीत्या तारतम्यम् अभावे वक्तुं शक्यते वा? घटाभावे अत्र ईषद् घटाभावः वर्तते, तत्र अधिकः गाढः घटाभावः अस्ति। उपचयापचयादिकं वक्तुं शक्यते वा? न शक्यते। अत एव तमः अवस्थाविशेषवत् उपचयादि अवस्थाविशेषवत्तया प्रकर्ष निकर्ष रूप अवस्थाविशेषवत्तया भावरूपम् इति स्वीकर्तव्यम्। एका युक्तिः। रूपवत्वाच्च अभावस्य रूपं भवति वा? तमः कृष्णरूपतया दृश्यते, चक्षुषा दृश्यते कृष्णरूपं तमः। तथा च रूपवत्वं कुत्र भवति? द्रव्ये एव भवति, भावपदार्थे अभावे न भवति। तेनापि द्रव्यत्वं ज्ञायते। किञ्च द्रव्यत्वं यदा ज्ञातम् उपचयादि अवस्थावत्वात् रूपवत्वाच्च यदा द्रव्यत्वं ज्ञातं तर्हि द्रव्यत्वेनैव भावरूपत्वं सिद्ध्यति तमसः। अनुमानेन तमसः भावरूपत्वं युक्त्या साधितम्। इदानीं तार्किकः तत्र विरोधम् उपस्थापयति। ननु तमः न भावः भावोत्पत्तिप्रतीतिकारणविधुरत्वात्। द्वयं स्वीकर्तव्यम्। उत्पत्तिकारणविधुरत्वात् प्रतीतिकारणविधुरत्वात् द्वयमपि निरूपणीयम्। हेतुः उक्तः, तस्य उपपादनं तु कर्तव्यम्। घटाभाववत्। घटाभावस्य उत्पत्तिः केन भवति इति ज्ञायते वा? नास्ति, उत्पत्तिर्नास्ति, अत्यन्ताभावः नित्यः। एवं तस्य घटाभावस्य प्रतीतिस्तु भवितुमर्हति खलु। तत्र भावरूपत्वं नास्ति इति समीचीनं। तमः न भावरूपम् इत्येव खलु आरब्धम्। तथा च भावरूपत्वं नास्ति, भाव उत्पत्ति प्रतीति कारणमपि नास्ति। एतद्वयं घटाभावे दृष्टान्ते अस्माभिर्दृश्यते। तस्मात् अयं दृष्टान्तः समीचीनः। तथा हि कथमेवमुच्यते इति निरूप्यते। किं तमसश्चतुर्विधाः परमाणवः उपादानकारणम् उत अन्यत्? तार्किकाणां मते पृथिव्यादिभूतचतुष्टयस्य परमाणवः भवन्ति। चतुर्विधाः परमाणवः: पार्थिवपरमाणवः, जलपरमाणवः, तेजः परमाणवः, वायुपरमाणवः। आकाशस्य भूतस्य विभुत्वात् परमाणवः न सन्ति। एवञ्च चतुर्विधा एव परमाणवः सन्ति। ते एव परमाणवः तमसः उपादानकारणम् इति उच्यते वा? तार्किकः पृच्छति। उत अन्यत् एतदपेक्षया भिन्नं किञ्चित् तमः परमाणुः इति स्वीक्रियते वा? न आद्यः तेषां द्व्यणुकादिक्रमेण कार्यारम्भकत्वात् आलोकविनाशसमनन्तरं झटिति महान्धकारः। चतुर्विधाः ये परमाणवः सन्ति तैः महत् द्रव्यं कथम् आरभ्यते इति ज्ञायते वा? प्रथमतः सर्वे परमाणवः सन्ति। तत्र परमाणुद्वयसंयोगो भवति। परमाणुकर्मणा परमाणुद्वयसंयोगो भवति, तेन द्व्यणुकम् उत्पद्यते। अनन्तरं त्रयाणां द्व्यणुकानां संयोगो भवति, तदा त्रिणुकम् उत्पद्यते। इदमेव अस्माकं दर्शनयोग्यम् अतिसूक्ष्मं द्रव्यं त्रिणुकमेव। ततः अर्वाक् यदस्ति द्व्यणुकं परमाणुर्वा तत् अस्मदादि ग्रहणयोग्यं नास्ति, नाम प्रत्यक्षेण न गृह्यते। इतः परं त्रिणुकाः अनेकेषां त्रिणुकानां संयोगेन ततोपि महत् उत्पद्यते। अनेकेषाम् अवयवानां पुनः पुनः संयोगेन क्रमेण
महापृथिवीपर्यन्तम् उत्पद्यते। परन्तु महापृथिवीपर्यन्तम् उत्पत्त्यर्थं तत्र कियान् कालः अपेक्षते। परमाण्वस्थातः इदानीं यथा पृथिवी दृश्यते एतादृश पृथिवी निष्पत्ति पर्यन्तं महान् कालः अपेक्षते, तदा एव निष्पत्तिः स्यात्। अस्तु, एवं यदि तमः परमाणवः तमसः आरम्भकाः भवेयुः तदा परमाणुद्वयस्य योजनेन तमोद्वणुकं तमस्त्रिणुकं तदपेक्षा एकम् अन्यदवत् तमः तमोवयवी एवं रीत्या महत्तमः उत्पद्यते इति क्रमेण वक्तव्यम्। परन्तु अनुभवः कथं वर्तते इति पश्य। आलोकः आगतः, इदानीं लैट् अस्ति, आलोकः अस्ति, तमः नास्ति। आलोकः गतः, अग्रिमक्षणे तमः अनुभूयते वा न वा? कियत्तमः, महत्तमः, सर्वत्र तमो व्याप्तं भवति। आकाशवत् तथा सर्वत्र व्याप्तं तमः अस्माभिरनुभूयते। तमः परमाणुभिः एतादृशं महत्तमः उत्पाद्यते चेत् तस्य कृते महान् कालः भविष्यति। परन्तु समनन्तरम् आलोकविनाशसमनन्तरमेव तमः अस्माभिरनुभूयते इति कृत्वा परमाणुभिः तमः आरब्धम् इति न स्वीकर्तुं शक्यते। नाद्यः तेषां द्वणुकादिक्रमेण कार्यारम्भकत्वात् आलोकविनाशसमनन्तरं झटिति महान्धकार अनुपलम्भप्रसङ्गात्। तर्हि आलोकविनाशसमनन्तरमेव अन्धकारोपलब्धिर्न स्यात्। अयं दोषः। न द्वितीयः, नाम पार्थिवादिपरमाणुभिः तमसः आरम्भो नास्ति, तमः परमाणुः इति पृथगेव अस्तु इत्युक्ते न द्वितीयः अन्यस्यानुपलम्भः। तादृशपरमाणवः अप्रामाणिकाः, नोपलभ्यन्ते। आलोकवितते देशे निमीलितनयनस्य उपलभ्यमानं तमः न बाह्यम् असम्भवात् न आन्तरम्। आन्तरस्य अतिसन्निहितत्वेन चाक्षुषत्वानुपपत्तेः तार्किकः एव वदति। एवञ्च तमसः उत्पत्तिकारणम् इदानीं न निरूप्यते। परमाणवः न सन्ति, उत्पत्तिकारणं किमपि नास्ति, अतः भावत्वं न सम्भवति इति एका युक्तिः। प्रतीतिकारणमपि नास्ति। कथं नास्ति? निमि आलोकेन वितते, आलोकः विततः यस्मिन् देशे वर्तते तत्रापि अक्षिनिमीलने सति तमः उपलभ्यते। एवं क्रियते चेत् अन्धकारः उपलभ्यते। कुत्र वर्तते अन्धकारः? बहिः नास्ति, न बाह्यं तत् तमः। असम्भवात्, आलोकः खलु वर्तते पुरतः, तर्हि आलोके कथं तमः स्यात्? अतः तन्नास्ति। आन्तरं तमः इति उच्यते चेत् चक्षुषः अन्तः यद्वर्तते तत् चक्षुषा न द्रष्टुं शक्यते। न आन्तरम्, आन्तरस्य अतिसन्निहितत्वेन चाक्षुषत्वानुपपत्तेः। चक्षुषः किञ्चित् द्रष्टव्यं चेत् तत् चक्षुषः किञ्चित् दूरे भवेत्। साक्षात् चक्षुषेव अन्तः गतं चेत् तन्न द्रष्टुं शक्यते चक्षुषः। एवञ्च आन्तरं तमः चक्षुषा न द्रष्टुं शक्यं चाक्षुषत्वानुपपत्तेः। अन्यथा चक्षुस्संयुक्त अञ्जनस्यापि ग्रहणप्रसङ्गात्। अञ्जनं चक्षुषी क्रियते खलु, तत् चक्षुषा न गृह्यते, स्वकीयचक्षुषीकृतम् अञ्जनं न गृह्यते। तथा च सत्ता प्रतीतिकारणयोः अभावात् तमसः भावरूपत्वं न सम्भवति। तथा च रूपवत्वादि प्रतीतिः विभ्रमः इति। एवञ्च प्रकाशस्य अभाव एव तमः। एवञ्च प्रकाशः यदा विनष्टः तर्हि अभावस्य उत्पादनं तु अस्माभिर्न करणीयमस्ति। अभावस्य विद्यते, स एव अभावः तथा प्रतीयते। एवञ्च प्रकाशस्य अभावे रूपवत्ता प्रतीतिः भ्रान्तिमात्रम् इति तार्किकः स्वमतम् उपस्थापयति। तथा च प्रकाशाभावयोः प्रतियोग्यभावरूपत्वात् तमः प्रकाशवत् इति दृष्टान्तो विषमः इति आक्षेपः। तत्र उच्यते न परमाणुभिर्वा अविद्यया वा झटिति महाविद्युदादिवज्जन्मोपपत्तेः। समाधानमेवमुच्यते। किमपि परमाणुर्वा भवतु तद् मया नोच्यते। त्वदीयप्रक्रियानुसारेण तमसः द्रव्यत्वाङ्गीकारे तदर्थम् एकः पञ्चमविधः परमाणुः स्वीक्रियते चेत् परमाणुभ्यः तत् अन्वयो तदारम्भो भवतु नाम। परन्तु शीघ्रं भवति इति स्वीकुर्मः। कदाचित् केचन पदार्थाः
झटित्येव उत्पद्यन्ते, केचित् क्रमेण विलम्बेन उत्पद्यन्ते। अयं स्वभावः कारणानाम्। एवञ्च तमः परमाणूनाम् अयं स्वभावः यज्झटिति कार्योत्पादकत्वम् इति वा कल्पयितुं शक्यते, अथवा वेदान्तमतानुसारेण अविद्या इति एकम् अस्ति, मूलाविद्या, तया अविद्यया एव झटिति महाविद्युदादिवत् महाविद्युदादिवत् इति अतएव दृष्टान्तः। इदानीं झटिति विद्युत् मेघे उत्पद्यते खलु, तत्र किं तेजः परमाणुसंयोगेन द्विणुकं द्विणुकेन त्रिणुकम् इति रीत्या उत्पद्यते वा? तावत्पर्यन्तं नैव तिष्ठति। एवत् झटिति महाविद्युत् उत्पद्यते, अपरस्मिन् क्षणे अदृश्यतां गच्छति। तद्वदेव तमसः अपि तमः परमाणुभिर्वा अथवा अविद्यया वा झटिति उत्पत्तिः सम्भवति। निमीलितनयनस्यापि प्रतीति विषये अपि उच्यते। निमीलितनयनस्यापि आन्तरमेव तमः प्रतीयते। अन्तः विद्यमानं तमः तदानीं दृश्यते, बहिः तमः नास्ति, आलोकप्रदेशः वर्तते, तमः प्रतीयते। न च अञ्जनग्रहणप्रसङ्गः। आन्तरं गृह्यते चेत् अञ्जनस्यापि किमर्थं ग्रहणं न भवति इत्युक्ते तस्य अयोग्यत्वात्। अञ्जनम् अत्र कृतं चेत् तद् योग्यं न भवति, चक्षुर्ग्रहणयोग्यं न भवति इति स्वीकुर्मः। अस्य तु ग्रहणयोग्यत्वम्, अन्तः विद्यमानस्य तमसस्तु ग्रहणयोग्यत्वं वर्तते। कथमिदम् अस्य योग्यत्वम् अस्ति तत्र योग्यत्वं नास्ति इति कथम् इत्युक्ते फलबलेन योग्यता कल्प्यते। अस्य च फलबलेन योग्यत्वः अन्तर्विद्यमानस्यापि तमसः चक्षुर्ग्रहणयोग्यत्वमस्ति, अञ्जनस्य योग्यत्वं नास्ति इति फलबलेन कल्प्यं। फलं नाम ग्रहणं भवति खलु, अक्षिनिमीलने सति तमसः ग्रहणं भवति, अतः एव इदमेव फलम्। एतादृशफलबलादेव एवं योग्यता कल्पनीया। अतः रूपवत्वादिप्रतीतेर्बाधकाभावात् भावरूपमेव तमः न अभावरूपम्। प्रकाशोऽपि भावरूपः, तमः अपि भावरूपम्। अतः उभयोर्भावरूपयोरेव विरुद्धयोः दृष्टान्तता। इदानीं वैषम्यं नास्ति दृष्टान्तदार्ष्टान्तिकयोः। अतः जातं भावरूपमेव न अभावरूपम् इत्यत्र इदानीं युक्तिरुच्यते। धर्मि प्रतियोगि प्रतीति निरपेक्ष प्रतीतित्वाच्च इति न दृष्टान्त वैषम्यम् अन्या युक्तिरुच्यते। अभावस्य प्रतीत्यर्थं धर्मि प्रतियोगी इति द्वयोः ज्ञानम् आवश्यकम्। कस्य अभावः कुत्र अभावः, तत्र कस्य इति प्रतियोगिनं विना अभावः इत्युक्ते न ज्ञायते। एवञ्च कुत्र नास्ति इति, नास्ति इत्युक्ते कुत्र नास्ति, किं नास्ति कुत्र नास्ति इति वक्तव्यम्। एवञ्च धर्मी अपि अपेक्षते, प्रतियोगी अपेक्षते। उभयोर्ज्ञाने सत्येव भूतले घटो नास्ति इति अभावप्रतीतिर्भवति। परन्तु तमः प्रतीत्यर्थं प्रकाशज्ञाने सत्येव तमः प्रतीतिः इति अस्ति वा? यस्य घटस्मरणं नास्ति, तत्र भूतले घटे असति अपि सः घटं न स्मरति इति कृत्वा घटाभावं न जानाति। घटस्मरणं नास्ति खलु, प्रतियोगिज्ञानं नास्ति। परन्तु यस्य प्रकाशस्मरणं नास्ति तस्यापि अन्धकारः उपलभ्यते। एवञ्च अन्धकारः यदि प्रकाशाभावरूपः स्यात् तर्हि धर्मिप्रतियोगिप्रतीतिं विना कथं प्रतीत्यालम्बनं भवेत्, कथं प्रतीयेत? परन्तु प्रतीयते। तस्मात् कारणात् तमः भावरूपं न अभावरूपम् इति स्वीकुर्मः। ततः कारणत्रयाभावान्नाध्यासो युक्तः। दृष्टान्तवैषम्यस्य परिहारो जातः। प्रकृते च अध्यासाभावे कारणत्रयं नास्ति इति कृत्वा हेतुः, अध्यासाभावे हेतुः कारणत्रये अभावः। अध्यासस्य यत् कारणत्रयं नाम सादृश्यं, पुनश्च संस्कारः, तादृश्य संस्कारः, अनन्तरं दोषः इति मन्ये पूर्वं किमुक्तं पूर्वस्मिन् पृष्ठे दोष संस्कार इति उच्यते। योग्यता, तादात्म्या विवेकग्रहोऽपि वर्तते खलु, भेदग्रहोऽपि अस्ति। अतः कारणत्रयाभावात् अविवेकः नास्ति, अध्यासो न सम्भवति, आत्मानात्मनोः अध्यासो न सम्भवति इति आक्षेपः।
इतः परं समाधानम् अत्रोच्यते किम् अध्यासस्य सत्त्वम् आपन्नूयते उत प्रतीतिः अध्यासस्य सत्त्वं नाम सत्यत्वम् अध्यासस्य सत्यत्वं नास्ति इति भवता उच्यते वा अध्यासः नैव प्रतीयते इति उच्यते वा आद्ये इष्टापत्तिः अध्यासः मिथ्या एव न सत्यः अतः सत्यत्वं नास्ति इत्युक्ते मम इष्टापत्तिः तस्य प्रतिविधानं मया न कर्तव्यम् अन्तेऽपि प्रतीतिरेव नास्ति आत्मानात्मनोः तादा अभेदप्रतीतिरेव नास्ति इति उच्यते चेत् वा उच्यते अन्तेऽपि किम् अप्रतीतिस्वरूपम् अप्रतीतिस्वरूपम् उत कारणम् नाम अपन्नूयते इति शेषः अप्रतीति इति न स्यात् प्रतीतिस्वरूपमेव अपन्नूयते वा उत प्रतीतेः कारणम् अपन्नूयते वा इति द्वेधा अत्र विकल्पः अत्र अप्रतीतिस्वरूपम् इति अस्ति प्रतीतिस्वरूपम् इति स्यात् अत्र पश्यामि प्राचीनम् इदं कथं द्रष्टव्यम् इदानीं तन्न दृश्यते मया पृष्ठसङ्ख्यापि अस्ति किल धर्मी न अस्तु इदानीं लब्धमिदं कथमस्ति किम् अप्रतीतिस्वरूपम् उत कारणं तथा न भवितव्यम् किं प्रतीतिस्वरूपम् अपन्नूयते इति अत्र स्वीकर्तव्यं प्रतीतिस्वरूपम् अपन्नूयते उत कारणम् अपन्नूयते इति अत्र भवितव्यम् अप्रतीति इति तु न आद्यः अहमिदं ममेदम् इत्यादि स्वरूपस्य प्रत्यक्षसिद्धत्वात् प्रतीतिस्तु वर्तते सर्वस्यापि अहं मनुष्यः इति प्रतीति नास्ति इति कः वदति सर्वस्यापि अस्ति प्रतीतिरस्ति परन्तु तस्य कारणं नास्ति इति उच्यते चेत् तदपि व्याहतं ये अपि द्वितीयेपि किं निमित्तकारणाभावः प्रसाध्यः उत उपादानकारणाभावः अध्यासं प्रति निमित्तकारणं नास्ति इति उच्यते वा उत उपादानकारणं नास्ति इति उच्यते वा न आद्यः अनाद्यविद्यावशात् आत्मानात्मनोः विवेकाग्रहे सति पूर्वपूर्वभ्रमाहितसंस्कारवशात् इदानीन्तन अध्याससिद्धेः बीजाङ्कुरवत् अनादित्वात् अस्तु अस्य समाधानं किमुच्यते अत्र आत्मानात्मनोः विवेकग्रहो नास्ति कुतः विवेकग्रहो नास्ति सम्यक् विरुद्धस्वभावत्वम् अस्ति खलु अस्तु परन्तु अविद्यावशादेव आत्मानात्मनोः समीचीनतया विवेकज्ञानं नास्ति अविद्यावृतत्वात् अविद्या एव तत्र प्रतिबन्धिका एवञ्च तद्वशादेव समो जायते अयञ्च भ्रमः पूर्वपूर्वभ्रमाहितसंस्कारवशात् जायते तत्र संस्कारोऽप्यस्ति पूर्वपूर्वभ्रमाहितसंस्कारवशात् इदानीन्तन अध्याससिद्धेः बीजाङ्कुरवत् अनादित्वात् इदं प्रथमः अध्यासः इति कोऽपि अध्यासः नास्ति यः आत्मानात्मनोस्तादात्म्याध्यासः गृह्यते तत्र सर्वत्रापि ततः प्रागेव तादात्म्याध्यासो वर्तते एवञ्च तज्जन्यसंस्कारः उत्तरोत्तराध्यासस्य उपयोगी भवति सादृश्यं नास्ति इति उक्तं सादृश्यं किञ्चिदस्ति इति कल्प्यतां यथा सादृश्यं सामान्यतः अन्यत्र कथं भवति गुणावयव सामान्यलक्षणसादृश्याभावेपि
गुणसामान्यम् अवयवसामान्यं वा सादृश्यम् अन्यत्र भवति। नैयायिकाभिमतं सादृश्यम् इदन्न, इदन्तु मीमांसकाभिमतं सादृश्यम्। गुणसामान्यम्, अत्रापि कश्चन गुणः अस्ति, तत्रापि कश्चित् गुणः अस्ति। अनयोः गुणयोः सजातीयत्वम् अस्ति चेत् तदा धर्मिणोः इदमेव सादृश्यम्, इदं गुणसामान्यकृतं सादृश्यम् इति उच्यते। अवयवसामान्यकृतं सादृश्यं क्वचित् भवति। गुणः तथा नास्ति चेदपि अवयवस्तादृश एव वर्तते, यथा तस्य अवयवः वर्तते तत्सदृशः अत्रापि वर्तते इति यदा उच्यते तदा अवयवयोः सामान्यं स्वीकृत्य अवयविनोः सादृश्यम् इति वर्ण्यते। एतच्च मीमांसकाभिमतं सादृश्यम्। इदानीम् आत्मानात्मनोः इदं द्विविधमपि सादृश्यं न सम्भवति। आत्मा निर्गुणः इति कृत्वा तत्र गुणकृतं सादृश्यं वक्तुं न शक्यते। निरवयवः इति कृत्वा अवयवकृतसादृश्यमपि नास्ति, तद्वयं मास्तु। तथापि सादृश्यान्तरं वा केतकी सर्पगन्धयोरिव सादृश्यान्तरं वा, तत्र एवम् उच्यते। केतकी वर्तते खलु, यत्र केतकी वृक्षः वर्तते तत्र सर्पः भवति इति प्रसिद्धिरस्ति। तर्हि केतकी अतीव गन्धवती भवति, तत्र सर्पस्य अपि गन्धः वर्तते इति कथयन्ति। तर्हि इदानीं केतकी गन्धस्य सर्पगन्धस्य च सादृश्यं वर्तते इति कश्चन व्यवहारः अस्ति। तर्हि तादृशव्यवहारे केतकी गन्धसदृशः सर्पगन्धः इति उच्यते चेत् किं तत्र गन्धयोः गुणकृतम् अवयवकृतं वा सादृश्यं वक्तुं शक्यते वा? शक्यते। अतः किं स्वीकर्तव्यं? गुणावयवसामान्यलक्षणमेव सादृश्यम् इति न, तद्भिन्नमपि सादृश्यं भवितुम् अर्हति। यथा एतद्गन्धस्य तद्गन्धस्य च सादृश्यं वर्तते। तर्हि गुणस्य गुणे अभावात् गुणकृतम् इदं सादृश्यम् इति न वक्तुं शक्यते। गुणस्य निरवयवत्वात् अवयवकृतं सादृश्यम् इत्यपि वक्तुं न शक्यते। तथापि सादृश्यमस्ति खलु, तद्वद् आत्मानात्मनोरपि यत्किञ्चित् सादृश्यं भवितुमर्हति इति वा। पीतशङ्खः इत्यादाविव तादृश्यज्ञानम् अहेतुरिति वा कल्पनीयम्, अथवा सर्वत्र अध्यासे सादृश्यज्ञानं नापेक्ष्यते। कामलदोषवतः तत्र शङ्खः पीततया दृश्यते, तत्र किं सादृश्यं वर्तते? किमपि सादृश्यं नास्ति। एवञ्च सादृश्यज्ञानं पीतशङ्खः इति अध्यासेन हेतुः दोषः अस्ति चेत् सः अध्यापयितुमर्हति इति वा कल्पनीयम्। तद्वदेव अत्रापि दोषोऽस्ति इति कृत्वा आत्मानात्मनो तादात्म्याध्यासः भवितुमर्हति। अस्तु, निमित्तकारणं लब्धम्, उपादानकारणं नास्ति इति कृत्वा अध्यासः आक्षिप्यते इत्युक्ते तदपि न, नान्त्यः मिथ्याभूत अनादि अज्ञानस्यैव उपादानत्वात् मिथ्याज्ञाननिमित्तः इत्यनेन एवं लभ्यते। मिथ्याभूतम् अनादि अज्ञानं भावरूपम् एकमस्ति, तदेव उपादानम् अध्यासस्य। अतः उपादानाभावात् अध्यासो नास्ति इति न वक्तुं शक्यते। इदानीं प्रश्नः, न च तत्र मानाभावः उपादानभूतम् अनादि अज्ञानं वर्तते इति भवता उच्यते। तस्मिन् अज्ञाने किं प्रमाणम्? अहमज्ञः माम् अन्यञ्च न जानामि, त्वदुक्तार्थं न जानामि, संख्यां धर्मं वा न जानामि इति विषय विशिष्ट अज्ञानस्य अनुभवसिद्धत्वात् मानाभावः इति न वक्तव्यम्। अनुभव एव प्रमाणम् अज्ञाने। कथम्? अहमज्ञः इति जानाति, किमपि न जानामि इति स्वयमेव अनुभूय वदति। तदुक्तार्थं न जानामि इति वदति। मया कश्चन अर्थः उक्तः, त्वया ज्ञायते वद, मया न ज्ञायते इति झटिति वदति। अत्र संख्या का वर्तते इति पृष्टे कस्मिंश्चित् विषये अहं संख्यां न जानामि इति वदति। धर्मं जानाति वा इत्युक्ते न जानामि इति वदति। एवमेव कः धर्मः कृतः अस्ति ज्ञायते वा भवता इत्युक्ते न जानामि। एवञ्च विषयविशिष्ट अज्ञानः सर्वस्य अनुभवसिद्धः। तदा तार्किकः पृच्छति, अज्ञानम् अत्र भावरूपं न, ज्ञानाभावः एव अत्र अज्ञानं पदेन व्यवह्रियते, न च ज्ञानाभावविषयः एव अयम् अनुभवः इति न च। कुतः? धर्मि प्रतिपत्त्यप्रतिपत्योः ज्ञानाभावप्रतीत्ययोगात्। ज्ञात्वा खलु सः न जानामि इति वदति, अज्ञानं ज्ञात्वा। किन्तु अज्ञानज्ञानार्थम् अज्ञानं यदि ज्ञानस्य अभावरूपं स्यात्
तदा अभावप्रतीत्यर्थं तस्य धर्मिज्ञानं प्रतियोगिज्ञानं च अपेक्षते। अहं किमपि न जानामि इति यदा वदति तदा किमपि न जानामि इति कथं वक्तुं शक्यते। यतः तादृशज्ञानाभावस्य प्रतीत्यर्थं धर्मिज्ञानम् अपेक्षते, ज्ञानरूपप्रतियोगिज्ञानम् अपेक्षते। ज्ञानद्वयमस्ति चेत् तदेव ज्ञायते, तस्य विषयः ज्ञायते इति कृत्वा ज्ञान अभावः वक्तुं न शक्यते। एवञ्च धर्मि प्रतियोगी रूप ज्ञान कारणाभावात् तदेव उच्यते प्रतीत्ययोगात्। आद्ये प्रतियोगिसत्वात् धर्मि प्रतियोगी ज्ञानाभाव प्रतीत्य नाम प्रतिपत्ति अप्रतिपत्त्योः विकल्पः धर्मि प्रतिपत्तिः धर्मि प्रतिपत्तौ सत्यां धर्मिज्ञानमेव अस्ति इति कृत्वा अभावो नास्ति। धर्मि अप्रतिपत्तौ अभाव ज्ञानाभाव प्रतीति कारणाभावात् ज्ञानाभाव प्रतीतिः न भवितुमर्हति इति द्वेधापि ज्ञानाभाव प्रतीतिर्न भवति इति साध्यते। आद्ये प्रतियोगिसत्वात् नाम धर्मि प्रतिपत्तिः अस्ति चेत् तदानीं प्रतियोगी एव वर्तते। ज्ञानमस्ति, प्रतिपत्तिर्नाम ज्ञानमेव। अन्ते धर्मि प्रतिपत्तिरनास्ति इति उच्यते चेत् धर्मि प्रतियोगी ज्ञानरूप कारणाभावात् पूर्वम् एवं वक्तव्यम्। एकं पदं त्रुटितम् इति अहं चिन्तयामि। न च ज्ञानाभाव विषये एव अयमनुभवः, धर्मि प्रतियोगी प्रतिपत्त्यप्रतिपत्त्योः ज्ञानाभाव प्रतीत्ययोगात् प्रतियोगी इति पदं त्रुटितम् इति मम भाति। अन्ते धर्मि प्रतियोगी ज्ञानरूप कारणाभावात्। इदानीं पुनः प्रश्नः, ननु भावरूप अज्ञानस्यापि प्रतियोगिज्ञानाधीननिरूपणत्वेन तत्सत्त्वे अज्ञानविरोधः। भावरूप अज्ञानस्यापि ज्ञानं विरोधि खलु। तर्हि अत्र प्रतियोगिज्ञानमत्र अस्ति। न जानामि इति वदति खलु। न जानामि इति कथनीयं चेत् ज्ञानं जातव्यमस्ति, अन्यथा न जानामि इति शब्दप्रयोगः कर्तुं न शक्यते। एवञ्च प्रतियोगिज्ञानम् अस्ति चेत् अज्ञानं कथं तिष्ठेत् तस्मिन् विषये? अत्र विरोधः अस्ति खलु इत्युक्ते तदा उच्यते न तदसत्त्वे ननु इति पूर्वपक्षे एव चलति। तदसत्त्वे निर्विषयाज्ञानानुभवः स्यात्। यदि प्रतियोगिज्ञानं नास्ति तर्हि किं विषयकम् अज्ञानम् अनुभूयते? केवल अज्ञानानुभवः इति नास्ति। तदुक्तमर्थं न जानामि, इदन्न जानामि, तन्न जानामि इति विषयविशिष्टतया खलु अज्ञानम् अनुभूयते। तर्हि विषयोऽपि ज्ञायते, तर्हि विषयज्ञानमेव विरोधी, कथम् अज्ञानं तिष्ठति तव मतेऽपि इति प्रश्नः। न च एवं दृश्यते इति चेत् न। यदि अन्तःकरणवृत्तिरूपं प्रतियोगिज्ञानं तदा विरोधः। साक्षिरूपं तु ज्ञानम् अज्ञानं विषयीकुर्वत् तद्व्यावर्तकतया तद्विषयमपि विषयीकरोति, न च साक्षिणो न विषयीकरोति। अत्र एवमुच्यते वृत्तिरूपं ज्ञानं यदस्ति, प्रमाणजन्यं वृत्तिरूपं ज्ञानं, तत् अज्ञानस्य निवर्तकं विरोधी भवति। इदानीम् अज्ञानस्य यो विषयः सः प्रमाणेन अनेन न ज्ञायते। तद्विषयज्ञानं प्रमाणेन न जातं, किन्तु अज्ञानस्य साक्षिभास्यत्वात् सविषयकम् अज्ञानं साक्षिभास्यं वर्तते। साक्षिज्ञानं तु अज्ञानस्य साधकं न विरोधी, अतः कोऽपि क्लेशो नास्ति। यदि अन्तःकरणवृत्तिरूपं प्रतियोगिज्ञानं तदा विरोधः। प्रतियोगिज्ञानं नाम अज्ञानविषयज्ञानं। साक्षिरूपं तु ज्ञानम् अज्ञानं विषयीकुर्वत् इदमेव ज्ञानम् अज्ञानं प्रकाशयति। एवञ्च अज्ञानं विषयीकुर्वत् तद्व्यावर्तकतया तद्विषयमपि विषयीकरोति। ज्ञानस्य विषयमपि ज्ञानं प्रकाशयति। एवमेव अज्ञानद्वारा अज्ञानविषयमपि प्रकाशयति। न तु इदं निवर्तयति, अज्ञानं निवर्तयति साक्षी। न च साक्षिणः न बहिः स्वातन्त्र्यं। बाह्यघटादिः साक्षिभास्यो नास्ति खलु। बहिर्विषये कथं साक्षिभास्यत्वं भवता उच्यते? अज्ञानस्य विषये इत्युक्ते साक्षात् नास्ति, परन्तु अज्ञानद्वारा भवितुमर्हति इति उच्यते। यथा ज्ञातताद्वारेण तद्विषयं विषयीकरोति, तद्विषयं बाह्यमपि विषयीकरोति साक्षी, एवम् अज्ञातताद्वारेण तद्विषयमपि विषयीकरोत्येव। एवञ्च सर्वं वस्तु ज्ञाततया अज्ञाततया वा साक्षिचैतन्यस्य विषयो भवति इति वेदान्तसिद्धान्तः।
इदं ज्ञायते वा इत्युक्ते ज्ञायते अहं जानामि तद्वस्तु इति ज्ञानद्वारा साक्षिविषयः। इदं ज्ञायते वा न जानामि इति वदति चेत् अज्ञानद्वारा सः विषयः भवति। एवञ्च सर्वं वस्तु किमपि तादृशं वस्तु नास्ति यत् साक्षिणः अविषयः, परन्तु किञ्चित् ज्ञाततया विषयः, किञ्चित् अज्ञाततया विषयः अन्यत् सर्वम् इति। तत्र ज्ञाततोत्पत्तौ प्रमाणव्यापारापेक्षा, विषयो ज्ञाततया यदा साक्षिणा ग्राह्यः तदा ज्ञातता अपेक्षते खलु, तदानीं प्रमाणेन ज्ञानं जननीयमस्ति, तदा एव ज्ञाततया विषयः साक्षिग्राह्यो भवितुमर्हति। अज्ञाततायास्तु अनादित्वेन अनुत्पन्नत्वात् प्रमाणप्रवृत्तिं विनापि तद्विषयस्य साक्षिभास्यत्वोपपत्तेः। सम्यक् उक्तम्। ज्ञाततया घटादिविषयः साक्षिणा भासनीयश्चेत् तदा ज्ञानम् अपेक्षते, प्रमाणेन तस्य ज्ञानम् उत्पन्नं चेदेव तादृशज्ञानविषयता ज्ञातता घटे भवति, ज्ञाततया साक्षिभास्यो भवेत् घटः। ज्ञानोत्पत्त्यभावे तथा न भवेत्। परन्तु अज्ञातता विषये एवं नास्ति। अज्ञानं तु अनादि, अतः अज्ञातता अनादितः वर्तते। अज्ञातता सम्पादनार्थं किञ्चित् कारणम् अस्माभिर्न अन्वेष्टव्यम्। तथा च अज्ञाततायास्तु अनादित्वेन अनुत्पन्नत्वात् प्रमाणप्रवृत्तिं विनापि तद्विषयस्य अज्ञानविषयस्य अज्ञाततया साक्षिभास्यत्वम् उपपद्यते। साक्षिणश्च अज्ञानसाधकत्वेन तद्बाधकत्वायोगात् इति। साक्षी अज्ञानस्य साधकः न तु बाधकः इति प्रत्यक्षप्रमाणपर्यन्तम् अज्ञाने प्रत्यक्षप्रमाणं पर्यन्तं निरूपितम्। इतः परम् अनुमानप्रमाणमस्ति। अनुमानप्रमाणम् अस्माभिः अग्रिमकक्ष्यायां निरूप्यते। इदानीम् उक्तस्य विषयस्य सारः संक्षेपेण उच्यते भाषया। अत्र तमिळ्भाषया उच्यते। ஆத்மாவுக்கும் அனாத்மாவுக்கும் தாதாத்மியாத்தியாசமோ தாதாத்மியாத்தியாசனம் வச்சுப்போம். அது இதனுடைய தர்மம் அதுல தெரியறது, அதனுடைய குணம் இதுல தெரியறதுங்கிற தர்மாத்தியாசனம் வர முடியாது ஒரு ஆக்ஷேபம். இல்ல அதுக்கு முன்னாடி மங்களாச்சரணம் இல்லைன்னு ஆக்ஷேபம் இல்லையா, அதை சொல்லி விடுறேன். எல்லாரும் புஸ்தகம் ஆரம்பிக்கிறச்சே, கிரந்தம் ஆரம்பிக்கிறதுக்கு முன்னாடி ஒரு மங்களாச்சரணம் பண்ணுவாரு. இவர் பாட்டுக்கு யுஷ்மதஸ்மத் பிரத்யேக கோச்சரயோகம்னு ஆரம்பிச்சிருக்காரு, மங்களாச்சரணத்தை காணுமே. மங்களாச்சரணம் இல்லைன்னா இவர் சிஷ்டாச்சாரத்தை உல்லங்கனம் பண்ணின்னு வர அவரு, இவர் சிஸ்டர் இல்லைன்னு ஆயிடுமே. இப்போ இவர் சொன்னதை நம்ம எப்படி கேட்க முடியும்? இது மாத்திரம் இல்ல, இவர் சிஸ்டர் இல்லைன்னு ஆச்சுன்னா வேற ஒரு ப்ராப்ளம் இருக்கு. என்னன்னு கேட்டா, இவருக்கே எல்லாம் தெரியும்னு சொல்ல முடியாது. இவரே தப்பா தெரிஞ்சுட்டு எழுதலாம் சில விஷயத்தை. அப்பிரதிபத்தி, விப்ரதிபத்தி, அந்நிதா பிரதிபத்தி, இதெல்லாம் வரலாம இருக்கு. பாஷ்யக்காரருக்கு சில சமயம் தெரியாமலே அவர் பாட்டுக்கு சூத்திரத்தை விட்டுட்டு போயிடலாம் பாஷ்யத்துல. சில சமயம் அப்படியும் இருக்கும் அந்நிதா பிரதிபத்தி. சில சமயம் அந்த சூத்திரத்துல சொன்னதுக்கு விரோதமா கூட இவர் புரிஞ்சுட்டு இருக்கலாம். இதெல்லாம் வந்துருமே. இவர் பாஷ்யத்தை எப்படி நம்ப கேட்டா, அதுக்கு பதில் என்ன சொன்னா, அப்பா யாரு சொன்னா அவர் மங்களாச்சரணம் பண்ணலேன்னு? மங்களாச்சரணம் பண்ணியிருக்கார். அதை எழுத வேண்டிய அவசியம் ஏற்படல. ஏன் ஏற்படலை அப்படின்னு கேட்டா, இங்கே மங்களாச்சரணம் அவர் ஆரம்பிச்ச வாக்கியத்திலேயே இருக்கணும். யுஷ்மதஸ்மத் பிரத்யேக கோச்சரயோகோ அப்படிங்கிறதுனாலே ஆத்மாவில அனாத்மாத்தியாசம் வர முடியாது அப்படிங்கிற ஆக்ஷேபத்தை தானே தெரிவிக்கிறார். எந்த ஆத்மாவில? சுத்தமான நித்திய சுத்த புத்த முக்த ஸ்வபாவமா இருக்கக்கூடிய ஆத்மஸ்வரூபத்துல கிடையாதுன்னு சொல்றார் ஆக்ஷேபத்துல. அப்ப நித்திய புத்த சுத்த ஆத்மஸ்வரூபத்தை அவர் ஸ்மரிச்சுட்டு இருக்காரா இல்லையா? அதை சொல்லித்தானே அதுல அத்தியாசம் வர முடியாதுன்னு சொல்றார். அந்த ஸ்மரணமே பரம மங்கள ரூபம். அதனால இங்க ஒன்றும் மங்களாச்சரணம் இல்லைன்னு கவலைப்பட வேண்டாம், இதே பெரிய மங்களாச்சரணம். அதனால அவர் பெரிய சிஸ்டர் தான். அவர் சொன்னதுல தாராளமா நாம நம்பலாம் அப்படிங்கிறது முதல் விஷயம். அடுத்தது யுஷ்மதஸ்மத் பிரத்யேக கோச்சர யோகங்கிறதுல 3 விதமா பேதம். ஆத்மாவுக்கும் அனாத்மாவுக்கும் ஒரு பேதம் இருக்கு. ரெண்டும் விருத்தமான சுபாவம் கொண்டதாக இருக்கு. அந்த விரோதங்கிறது என்ன அப்படின்னு கேட்டா, இது அதுவாகாது, அது இதுவாகாதுங்கிறது தான் விரோதம். ஆத்மா அனாத்மா ஆகாது, அனாத்மா ஆத்மா ஆகாது. இதுக்கு திருஷ்டாந்தமாக தமஸ் பிரகாசவத்துன்னு சொன்னார். இருட்டு வெளிச்சமாகுமா, வெளிச்சம் இருட்டாகுமா? இது ரெண்டும் பரஸ்பரமாக. இப்பேற்பட்ட விரோதம் தான் இங்க விவக்ஷிதம். வேற விதமான விரோதம் இங்க விவக்ஷிதம் இல்லை. விரோதம் பல நிமிஷம் சொல்லுவா லோகத்துல. இப்ப பத்தியகாத்தக லட்சணா விரோதா அப்படின்னு சொன்னா,
இந்த பூனையும் எலியும் வச்சு விடுவோம். பூனை எலி இருந்தா பூனை வந்து எலியை சாப்பிட்டுடும். ஆக பத்தியகாத்தக லட்சணா விரோதம். சகானவஸ்தான லட்சண விரோத பாவாபாவையோ கொச்சித் பாவையோரப்பி அதுக்கும் வரலாம். எப்படின்னு கேட்டா, இப்ப கடத்துவம் இருக்குன்னு சொன்னா அந்த வஸ்துல, இப்ப கடத்துவம் இல்லைன்னு அபாவம் இருக்காது. இது இருந்தா அது இல்லை. பாவயோகோ அதையும் சொல்லலாம். கடத்தும் இருந்தா அங்க படத்தும் இருக்காது. கடமா இருந்தா படமாகாது. கடத்தும் இருந்தால் படத்தும் இருக்காது. படத்தும் இருந்தால் கடத்தும் இருக்காது அங்க. இது சகானவஸ்தான் லட்சண விரோதம். இந்த விரோதங்கள்லாம் ஆத்மானாத்மாவுக்கு இல்லை. இது அதுவாக ஆகாது, அது இதுவாக தெரிய முடியாது. அதுதான் விரோதம் அப்படின்னு சொன்னார். ஆக இப்படியாக ஆத்மாவுக்கும் அனாத்மாவுக்கும் பேத கிரகம் இருக்கு. அது மாத்திரம் இல்லை, இன்னொன்னு இருக்கு. இன்னொன்னு என்னன்னா, இந்த யோக்கியத்தையே இல்லை. தாதாத்ம யோக்கியத்தையே எங்கேயாவது இருந்தா ஒரு பிராந்தியாவது சொல்லி வைக்கலாம். ஆனா அது கூட இல்லை. எப்படின்னு கேட்டா, நமக்கு அத்தியாசம் வரணும்னா அதுக்கு ஒரு சம்ஸ்காரம் தேவைப்படுறது. அந்த சம்ஸ்காரம் இதுக்கு முன்னாடி உள்ள அத்தியாசத்தால வரலாம், இல்ல ஏதாவது இதனால வரலாம். ஆனா ஆத்மாவுக்கும் அனாத்மாவுக்கும் அத்தியாசம் வர்றதுக்கு யோக்கியத்தையே இல்லைன்னு சொன்னா, அப்போ அதனுடைய தாதாத்மியாத்தியாசத்தால வந்த சம்ஸ்காரம் அடுத்த தாதாத்மியாத்தியாசத்துக்கு காரணமா இருக்குன்னு சொல்லவே முடியாது இல்லையா? அதனால அத்தியாசம் வர்றதுக்கு ஒரு காரணங்கள் இல்லாததுனாலே அத்தியாசம் வராது அப்படின்னு ஆக்ஷேபிச்சுட்டான். இந்த ஆக்ஷேப நடுப்புற தமோவாதம் வந்தது. தமசு பாவரூபம் அப்படின்னு சாதிச்சார். நையாயிகம் சொன்னா அது பிரகாசத்தினுடைய அபாவமாக்கம் அப்படின்னு. அதெல்லாம் இல்லப்பா, தமசு பாவரூபமா தான் சொல்லி ஆகணும். பிரகாசத்தினுடைய அபாவம் நீ சொல்லாத. அவன் என்னெல்லாமோ காரணம் சொன்னான். தமச பாவரூபம்னு வச்சுட்டா அது எதுல எப்படி வந்தது? அந்த திரவியம் அது பரமாணு தமஸ்பரமானு ஒரு சேர்ந்து தமோ துவனுக்கும் வந்து அப்புறம் திறனுக்கும் வந்து இப்படி கிரமமா வந்ததுன்னு சொல்ல முடியுமா? எவ்வளவு நாளை ஆகும்? திடீர்னு இந்த லைட் அணைஞ்சு போச்சுன்னு சொன்னா உடனே இருட்டு வந்து விடுறது. இவ்வளவு பெரிய இருட்டு வரத்துக்கு ரொம்ப லேட் ஆகுமே. இந்த பெரிய மகாபிருஷி பரமாணுலேருந்து வரத்துக்கு எவ்வளவு காலம் ஏற்பட்டு இருக்கு அப்படின்னு எல்லாம் சொன்னான். அதெல்லாம் இல்ல, அது வரத்துக்கு லேட் ஆகலாம். ஆனா இது சீக்கிரமா வந்துவிடலாம். எப்படின்னா மகா வித்யுத்வத்துன்னு சொன்னார். மின்னல் வருது, இவ்வளவு பெரிய மின்னல் இருட்டுல. அங்க என்ன ஒவ்வொரு தேஜோ துவனுக்கமா சேர்ந்து துவனுக்கம் உன்னுடைய பிரக்கிரியை எப்படி அப்படி வந்தாலும் அதி சீக்கிரமா வருதா இல்லையா? அப்ப அதே மாதிரி தமசனுடைய பரமாணு இருக்கும் பட்சத்துல அதுவும் சீக்கிரமா சேர்ந்து பெரிய தமசை உண்டாக்கிடுறது அப்படின்னு சொல்றதுல ஒன்றும் பிரச்சனை இல்லை, பண்ணலாம்னு ஒண்ணு. சித்தாந்தபடி சொல்லணும்னா அவித்யா நேரடியா அந்த தமசை உண்டாக்கி கொடுத்துரும். மூலாவித்யா நீ கவலையப்பட வேண்டாம், உன் பிரக்கிரியை எனக்கு கிடையாது, ஆரம்பவாதம் எனக்கு இல்லை, இதுல இருந்து சடார்னு வந்து விடலாம், பிரச்சனை இல்லைன்னு சொன்னார். அந்த அவித்யை இருக்குங்கிறதுக்கு என்ன பிரமாணம்னு கேட்டார். அதுக்கு இப்ப பிரமாணம் சொல்ல ஆரம்பிச்சார். இது பாரு, அவித்யத்து எல்லாருக்குமே தெரியுது, பிரத்யக்ஷ அனுபவம் இருக்கு. நான் சொன்னேனே அந்த விஷயம் தெரியுமா உங்களுக்கு அப்படின்னு கேட்டா தெரியாதுன்னு சொல்றானே. தெரியாதுன்னு தெரிஞ்சுன்னு தானே சொல்றான். தெரியாதுன்னு தெரிஞ்சிருக்கோ இல்லையோ? எப்படி தெரிஞ்சது? எப்படி தெரிஞ்சது அவனுக்கு? தெரியுது, அவனுடைய அனுபவம். எனக்கு தெரியலையே இது அப்படின்னு அனுபவம் இருக்கு. ஆக இந்த அஜ்ஞானம் அனுபவ சித்தம். அப்போ ஒருத்தன் சொன்னா அஜ்ஞானம்னு பேர் இருக்கு, அது ஞானத்தினுடைய அபாவம் தானே அப்படின்னு. இல்ல, ஞான அபாவமா இருந்தா அஜ்ஞானம் அது ஆக முடியாது, தெரியவே முடியாது. ஏன்னா அபாவம் தெரியணும்னா அதுக்கு பிரதியோகி தெரியணும், தர்மி தெரியணும். அது இங்கே இல்லை அப்படின்னு சொல்லணும். எது இல்லையோ அது தெரியணும், எங்க இல்லைங்கிறதையும் தெரியணும். அந்த அதிகரணமும் தெரியும். அது ரெண்டும் இல்லாம எப்படி தெரிய முடியும்? ஆக ஞானாபாவங்கிறது ஒரு அபாவமா இருக்கும் பட்சத்துல இவனுக்கு பிரதியோகி ஜானம் தர்மி ஜானங்கள்லாம் இருந்து கொடுத்தேயானால் அப்ப ஞானாபாவம் இல்லாத போயிடும். ஏன்னா ஞானமே இருக்கே, ஞானமே இருக்கு, அப்ப ஞான அபாவம் இல்லைன்னு விஷயம் இல்லாத போயிடும். அது இல்லைன்னு சொன்னா காரணம் இல்லாததாலும் ஞானாபாவம் தெரியாது. ஆக ஞானாபாவம் தெரியாது, அஜ்ஞானம் பாவரூபம்னு ஒத்துக்கோ. அப்ப கேட்டா அஜ்ஞானம் பாவரூபம்னு சொன்னாலும் ஞானம் அதுக்கு விரோதி தானே. அப்ப அஜ்ஞானத்துக்கு என்ன விஷயம்னு உங்களுக்கு தெரிஞ்சுதான் தெரியறதோ இல்லையோ, அஜ்ஞானம் தெரியும் போது அதோட விஷயமும் தெரியறதோ இல்லையோ, அப்ப அது விரோதம் இல்லையா? அதுக்கு என்ன பதில் சொல்றாருன்னா, இந்த இடத்துல சாட்சி பாஷ்யமானது அந்த அஜ்ஞானம், அஜ்ஞான விஷயம் கூட சாட்சி பாஷ்யம்தான். அப்ப அதனுடைய ஞானம் வந்து சாட்சி ரூபமானது. இந்த சாட்சி ரூபமான ஞானம் அஜ்ஞானத்துக்கு விரோதி. பிரமாணத்தினால அந்தஸ்கரண விற்பி வருவேன், அந்த விற்பி ரூப ஜானம் தான் அஜ்ஞானத்துக்கு விரோதி. அதனால ஒன்றும் பிரச்சனை இல்லை. சாட்சி பாஷ்யமாக அஜ்ஞானத்தை ஒத்துண்டதுனால சாட்சியாலேயே அந்த அஜ்ஞானத்துக்கு விஷயமும் தெரியப்படுத்துறது. இந்த விஷய ஞானம் விரோதி கிடையாது. அதனால பிரத்யக்ஷத்தினால அஜ்ஞானம், நான் சொல்றக்கூடிய அந்த பாவரூப அஜ்ஞானம் தெரியறது, அதாவது அனுபவத்தினால தெரியறது. இனிமேல்
அனுமானத்தை நிரூபணம் பண்ண இது அடுத்த கட்சியில வச்சுக்கலாம்.